श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डं चतुर्दशाधिकशततमः सर्गः। बहुनिदर्शनैः अयोध्यायाः कान्तिराहित्यं वाल्मीकी वर्णयति। प्रविष्टो भरतः सुमन्त्रं प्रत्ययोध्यायाः हतकान्तित्वं वर्णयन्नेव दुःखितमनाः पितुर्वेश्म प्रविवेश। स्निग्धगम्भीरघोषेण स्यन्दनेनोपयान् प्रभुः अयोध्यां भरतक्षिप्रं प्रविवेश महायशाः। बिडालोलूकचरितां चरितामालीन नरवारणां तिमिराभ्याहतां कालीमप्रकाशं निशामिव राहुशत्रोः प्रियां पत्नीं श्रिया प्रज्वलितप्रभां ग्रहेणाभ्युदितैनैकां रोहिणीमिव पीडिताम् अल्पोष्णाक्षुब्धसलिलां धर्मतप्तविहङ्गतां लीनमीनजशग्राहाम् कृशां गिरिनदीमिव विधूमाविव हेमाभां क्षिकामग्ने समुस्थितां हविरभ्युक्षितां पश्चाच्छिकां विप्रलयं गतां विध्वस्तकवचां रुग्णगजवाजिर तद्वजां हतप्रवीरामापन्नां तमूमिव महाहवे सफेनां सस्वनां भूत्वा सागरस्य मपुस्थितां प्रशान्तमारुतोद्धृतां जलोर्मिमिव निस्वनाम् त्यक्तां यज्ञायुधैः सर्वैरभिरूपैश्च याजकैः युत्या काले मुनिर्वृत्ते वेदीं तात गतरवामिव गोष्ठमध्ये स्थिता मातामचरन्तीं नवं तृणं गोष्ठशेन परित्यक्तां गवां पत्नीमिवोत्सुकां प्रभाकराद्यैः सुग्निद्धैः प्रज्वलद्भिरिवोत्तमैः वियुक्ता मणिभिर्जात्यैर्नवामुक्ता वलीमिव सहसा चरितां स्थानान् महीं पुण्यक्षयोद्गतां संहृतद्युतिविस्तारां तारामिव श्रुयुतां पुष्पनन्दां वसन्तान्ते वत्तभ्रमशालिनीं द्रुतदावाप्लिप्लित्वां क्लान्तां वनलतामिव सम्मूढनिगमां सर्वां संक्षिप्तविपणापनां प्रच्छन्न शशिनक्षत्रां ध्यामिवाम्बुधरैर्युमायुतां क्षीणपानोत्तमैः भग्नैः शरवैरभिसंवृतां हतशोण्डामिव ध्वस्तां पानभूमिमम् असंस्कृताम् वृक्नभूमितलां निम्नां वृक्नापात्रैः समावृताम् उपयुक्तोदकां मग्नां प्रपां निपतितामिव विपुलां विततां चैव युक्तपाशां तरस् विनां भूमौ बाणैर्विनिकृतां पतितां ज्यामि वायुधां भूमौ बाणैर्विनिकृतां पतितां ज्यामि वायुधात् सहसा युद्धशौण्डेन हयारोहेण वाहितां निक्षिप्तभाण्डमु
सृष्टां किशोरीमिव दुर्बलां शश्कतोयां महामत्स्यै कूर्मैश्च बहुभिर्वृतां प्रभिन्नन् तट विस्तीर्णां वापीमिव हृतीत्पलां पुरुषस्याप्रहृष्टस्य प्रतिषिद्धानुलेपनां सन्तप्तामिव शोकेन गात्रयष्टिमिभूषणां यष्टिमभूषणां प्रावृषि प्रविगाढायां प्रविष्टस्याभ्रमण्डलम् प्रच्छन्नां नीलजीमूतै भास्करस्य प्रभामिव निहतां प्रतिसैन्येन वडवापि वपातितां भरतस्तुरतस्थः श्रीमान् दशरथात्मजः वाहयन्तं रथश्रेष्ठं सारथिं वाक्यमब्रवीत् किं नु क्लवद्य गम्भीरो मूर्छितो निशाम्यते यथा पुरमयोध्यायां गीतवादित्र निस्वनः वारुणीमदगद्यश्च माल्यगन्धश्च मूर्छितः चन्दना गुरुगन्धश्च न प्रवाति समन्ततः यानप्रवरघोषश्च सुस्त्रिग्ध हयनिस्वनः प्रमत्तगजनादश्च महाशरथनिस्वनः देदानीं श्रूयते पुर्यामस्यां रामे विवासिते चन्दना गुरुगन्धाश्च महार्हाश्च वनस्रजः गते रामे हि तरुणा सन्तप्ता नोपबुज्यते वहिर्यात्रा न गच्छन्ति क्षिप्रमाल्यधरा नराः नोत्सवा सम्प्रवर्तन्ते रामशोकार्दिते पुरे साहि नूनं मम भ्रात्रा पुरस्यास्य द्युतिर्गता न हि राज्ययोध्येयं सासारे वार्जिनी क्षपा कदा नु खलु मे भ्राता महोत्सव इवागतः जनायिष्यत्ययोध्यायां हर्षं ग्रीष्म इवाम्बुदः तरुणै चारुवेशैश्च तरैरुन्नतगामिनि गामिभिः सम्पतत् बिरयोध्यायां नाभिभान्ति महापताः इति ब्रुवन् सारथिना दुःखितो भरतस्तदा अयोध्यां सम्प्रविश्यैव विवेश वसतिं पितुः तेन हीनां नरेन्द्रेण सिंहहीनां महामि गुहामिव तदा तदन्तःपुरमुज्झितप्रभं सुरैरिवोत् कृष्टमभास्करं दिनं निरीक्ष सर्वत्र विभक्तमात्मवान् मुमोच बाष्पं भरतः सुदुःखितः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे चतुर्दशाधिकशततमः सर्गः।